दर्शनादप्रसदसि जननात्कमलालये कास्यान्तु मरणान्मुक्तिः स्मरणादरुणाचलं करुणापूरितपाङ्गं शरणागतवत्सलं तरुणेन्दुजातामौलिं स्मरणादरुणाचलं समस्तजगदाधारं सच्चिदानन्दविग्रहं सहस्ररथसोपेतं स्मरणादरुणाचलं काञ्चनप्रतिमाभासं वाञ्छितार्थफलप्रदं मां च रक्षसुराध्यक्षं स्मरणादरुणाचलं बद्धचन्द्रजटाजूटम् अर्धनारीकळेभरं वर्धमानदयाम्बोधिं स्मरणादरुणाचलं काञ्चनप्रतिमाभासं सूर्यकोटिसमप्रभं बद्धव्याघ्रपुरिध्यानं स्मरणादरुणाचलं शिक्षया किल देवरी भक्तिक्षवेलकन्धरं रक्तया किल भक्तानां स्मरणादरुणाचलम् अष्टभूतिसमायुक्तम् इष्टकामफलप्रदं शिष्टभक्तिसमायुक्तान् स्मरणादरुणाचलं विनायकासुराध्यक्षं विष्णुब्रह्मेन्द्रसेवितं विमलारुणपादाब्जं स्मरणादरुणाचलं मन्दारमल्लिकाजाती कुण्डचम्पकपङ्कजैः इन्द्रदीपूजितां देवीं स्मरणादरुणाचलं सम्पत्करं पार्वतीशं सूर्यचन्द्राग्निलोचनं मन्दस्मितमुकाम्भोजं स्मरणादरुणाचलम् इति श्री अरुणाचलाष्टकं सम्पूर्णम्।